नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमो तस्मिञ्जराय श्रीमते पथीनां पतये नमो नमो तद्भुजाय विव्याधिनिरन्यानां पतये नमो नमो हरिकेशायोपवेदिने पुष्पानां पतये नमो नमो भवस्य हेत्ये जगदां पतये नमो नमो रुद्राय दादाविनेक्षत्राणां पतये नमो नमो सूदाय हन्द्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय गच्छानां पतये नमो नमो भुवन्दये वारिवस्कृतायौषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दय देवतीनां पतये नमो नमो कृष्णवेदाय धावते सत्त्वानां पतये नमो नमः नमः सहमानाय निव्याधिनः व्याधिनीनां पतये नमो नमो पगुपाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्जते वरिवञ्जते सायूनां पतये नमो नमो निचोरवे वरिजरायारण्यानां पतये नमो नमो स्काविभ्यो दिगासभ्यो मुष्णवां पतये नमो नमो असिमभ्यो नक्कन्दरभ्यः प्रगन्धानां पतये नमो नमो उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमो इषुमत्नभ्यो धन्वाविभ्यस्तवो नमो नमो आत्वानेनेभ्यः प्रतिददानेभ्यस्तवो नमो नमो आयश्चभ्यो विसृजद्भ्यस्तवो नमो नमो वश्यभ्यो विद्यद्भ्यस्तवो नमो नमो आसीनेभ्यः शयानेभ्यस्तवो नमो नमो स्वभद्भ्यो जाग्रद्भ्यस्तवो नमो नमो तिष्ठद्भ्यो दावद्भ्यस्तवो नमो नमो सभाभ्यस्तभापतिभ्यस्तवो नमो नमो अश्वेभ्यो वश्वपतिभ्यस्तवो नमः नमः आव्यादिनीभ्यो विविध्यन्तीभ्यस्तवो नमो नमो उगणाभ्यस्तृपतिभ्यस्तवो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्भ्युल्लकेभ्यस्तवो नमो नमो रदिभ्यो रदेभ्यस्तवो नमो नमो रदेभ्यो रदपतिभ्यस्तवो नमो नमो सेनाभ्यस्तेनानिभ्यस्तवो नमो नमो शत्रुभ्यः संहृतृभ्यस्तवो नमो नमो चक्षभ्यो रदगारेभ्यस्तवो नमो नमो कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमो पुञ्जित्तेभ्यो विषादेभ्यस्तवो नमो नमो इषकृभ्यो दण्डकृभ्यस्तवो नमो नमो मृगयुभ्यः शनिभ्यस्तवो नमो नमो शभ्यः शपतिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिपिष्टाय च नमो मेरुत्थमाय देशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वश्यीयते च नमो वृद्धाय संवृद्धने च नमो वक्रियाय च प्रथमाय च नमो वासवे चाचिराय च नमः शेख्याय च शिभ्याय च नमो ऊर्म्याय च वत्सन्याय च नमः स्रोतस्याय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापजन्याय च नमो च कन्याय च पुत्न्याय च नमः शोभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमो पूर्वैर्याय च भिल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः शवाय च प्रतिशपाय च नमो आशुषेणाय च आशुरथाय च नमः शूराय चापपिन्दते च नमो वन्मिने च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्घिने च श्रुतिमते च नमो तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय श्रुतधन्वने च नमः श्रुत्याय च वध्याय च नमः काट्याय च निभ्याय च नमः शूद्याय च धरस्याय च नमो नाद्याय वैशन्दाय च नमः कुव्याय च वट्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमो निद्रियाय च तप्याय च नमो वाप्याय च रश्मियाय च नमो वक्तव्याय च वक्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय धारुणाय च नमः शङ्खाय च पशुपतये च नमो उग्राय च भीमाय च नमो वक्रेवधाय च दुरेवधाय च
नमो हन्द्रे जह्नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्य नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेभ्याय च गुञ्जाय च नमः पाज्याय च वाज्याय च नमः प्रतरणाय चोत्तरणाय च नमः आदार्याय चालाध्याय च नमः शिष्याय च भिन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किरिण्याय च प्रबध्याय च नमः किंशिलाय च शयनाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृद्याय च निवेष्ठ्याय च नमः पांसव्याय च रजस्याय च नमः शुष्क्याय च हरिद्याय च नमोलभ्याय चोलभ्याय च नमः ऊर्व्याय च शूर्म्याय च नमः पर्ण्याय च वर्णशध्याय च नमो ममपुरमाणाय चाभिस्मते च नमः आखिदते च प्रक्षिदते च नमो वक्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमः विचिन्नकेभ्यो नमः आनर्हतेभ्यो नमः आमिवल्केभ्यो नमः द्रापे अन्धसस्पते दरिद्रं नीललोहिताम् येषां पुरुषाणामेषां पशूनां माभेर्मारोमो येषां किञ्चना ममताम् या ते रुद्रशिवातनो शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे दयानो मृडजीवसे इमां रुद्राय तवसे कवर्दिने क्षयद्वीराय प्रपरामहे मतिम् यथा नः शमसद्विपते चतुष्पते विश्वं पुष्टं ग्रामे अस्मिन्ननादुरम् मृडानो रुद्रोदनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यष्टं जयोष्टमनुराय जेभिदा तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो वर्धकं मानमुच्छन्दमुदमान उच्छिदं मानो भवति पितरं मोदमादरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषी मानो पोषुमानो पश्वेषु रीरिषः वीरान्मानो रुद्रभामिगो वदर्हविष्मन्धो नमसा विधेमते आराधे गोग्नमुदपूरुषग्ने क्षयद्वीराय सुन्नमस्ते ते अस्तु रक्षाजनो अधिजदेवा ब्रूह्यता जनः शर्मा यश्चतिवर्षा सुखिस्वदं गर्तसदं युवानं मृतं न भीममुपहत्ममुग्रम् मृडाचरित्रे रुद्रस्तवानो वन्यं ते अस्मन्निव बन्धुसेनाम् परिणो रुद्रस्य हेतुर्वृणक्तो परित्वेषस्य दुर्मतिरथायो अवस्थिरामहवद्भ्यस्तनुष्वमीढस्थोगाय तनयाय मृतयाम् मीढुष्टमशिवतमा शिवो न सुमना भवाम् परमे वृक्ष आयुधं निताय वृत्तिं वसान आदरविनागं विप्रतातिः विगिरितविलोहित नमस्ते यस्तु भगवः यास्ते सहस्रं हेतयो अन्यमस्मन्निव बन्धुता सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनमुखाकृतीम् सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषां सहस्रयोजनेयवधन्वानि धन्वसे अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अदे नीलग्रीवा शितिकण्ठा शर्वा अदक्षमादराम् नीलग्रीवा शितिकण्ठादिवं रुद्रा उपाश्रिता ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिता ये भूतानामधिपतयो विशिखासकवर्धिनः ये अन्येषु विविध्यन्ति पात्रेषु विपतोचनान् ये वधाम्बदिरक्षय ऐलभृतायुक्तः ये तीर्थानि प्रचलन् दृष्टावन्दो दशङ्गिनः य एतावन्दश्च भूयांसश्च दिशो रुद्रा विदस्तिरे तेषां सहस्रयोजनेयवधन्वानि धन्वसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो तमस्तेनो मृडयन्तु तेयं दिष्मो यश्चनो दष्ठितं बोधं भेदतामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता यो रुद्रो वग्नो यो अप्सु यो औषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु तमुष्टुभ्यः शिशुस्सुधन्वायो विश्वस्य क्षयति भेषजस्य यज्वामहे सौमनसाय रुद्रं नमोभिर्देवमसुरं भुवस्याम्
अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशजोऽयं शिवाधन्मर्शनः एते सहस्रमयुधं पाशा मृत्योर्मर्त्याय हन्तवे तान्यञ्जस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णुवे मृत्युर्मे पाहि ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ शान्ति शान्ति शान्तिः।